તમામ દર્શકોને મારા જય યોગેશ્વર પ્રાર્થના પ્રીતિ પેજ નંબર 38 શ્રી કૃષ્ણાષ્ટકમ. ભજે વ્રજે કમંડનમ સમસ્ત પાપખંડનમ સ્વભક્તચિત્તરંજનમ સદેવ નંદનંદનમ સુપીછગુછમસ્તકમ સુનાદવેણુહસ્તકમ અનંગરંગસાગરમ નમામિ કૃષ્ણનાગરમ મનોજગર્વમોચનમ વિશાલલોલલોચનમ વિદ્યુતગોપશોચનમ નમામિ પદ્મલોચનમ करारविन्दभूधरं स्मितावलोकसुन्दरं महेन्द्रमानधारणं नमामि कृष्णवारणं कदमसोनकुण्डलं सुचारुगण्डमण्डलं व्रजागणेकवल्लभं नमामि कृष्णदुर्लभं यशोदया समोदया सगोपया सनन्दया युतं सुखेकदायकं नमामि गोपनायकं सदेव पादपङ्कजं मदीयमानसे निजं दधानमूतमालकं नमामि नन्दबालकं समस्तदोषशोषणं समस्तलोकपोषणं समस्तगोपमानसं नमामि नन्दलालसं भूभरावतारकं भवाब्धिकरणधारकं यशोमतिकिशोरकं नमामि चित्तचोरकं ददन्तकान्तभङ्गिनं सदा सदालसङ्गिनं दिने दिने नवं नवं नमामि नन्दसम्भवं गुणाकरं सुखाकरं कृपाकरं कृपापरं सुरशिसन्निकन्दनं नमामि गोपनन्दनं नवीनगोपनागरं नवीनकेलिलम्पटं नमामि मेघसुन्दरं तडित्यबालसत्पटं समस्तगोपनन्दनं हृदयभुजेकमोदनं नमामि कुञ्जमध्यगं प्रसन्नभानुशोभनं निकामकामदायकं ददन्तचारुसायकं रसालवेणुगायकं नमामि कुञ्जनायकं विद्युद्धगोपिकामनो नमामि कुञ्जकानने प्रवृद्धवनिपायिनं यदा तदा यदा तथा तथैव कृष्णसत्कथा मया सदैव गीयतां तथा कृपा विधीयता प्रमाणिकाष्टकन्दयं जपत्यधीत्यय पुमान् भवे सनन्दनन्दने भवे भवे सुभक्तिमान् भवे भवे सुभक्तिमान् इति श्रीमद् चक्राचार्य विरचितं श्रीकृष्णाष्टकं सम्पूर्णम्।